जय श्री कृष्णा। आई एम प्रकाश पारगे एंड टुडे आई एम गोइंग टू रिसाइट 15th चैप्टर ऑफ श्रीमद् भगवद गीता। वसुदेव सुतं देवं कंस चाणूरमर्दनम देवकी परमानंदन कृष्णौ वंदे जगद्गुरुम श्री कृष्णौ वंदे जगद्गुरुम ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ पञ्चदशोऽध्यायः। श्री भगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके नारूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च समाप्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्त्वा ततः पदं तत्परिमार्गितव्यै यस्मिङ्गतानां निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणि निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्जैर् गच्छन्त मूलाः पदमव्ययन्तत् न तद्भास्यते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतश्च नातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानिकर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रैश्चक्षुस्पर्शनञ्च रश्नं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितौ वापि भुञ्जान्नौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मनव्यस्थितम् यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेत्सह यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीश्चर्वास् सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामय्यञ्चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मतस्मृतिर्जानपोहनञ्च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके शरश्चाक्षर एव च शरस्सर्वाणि भूतानि कूटस्थोक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रियमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्तक्षर्मतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूलो
जानाति पुरुषोत्तमं सर्वविद् भजति मां सर्वभावेन भारत इति गोयत्तमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यैश्च भारत। ओम तस्यदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायाय योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। ओम श्री कृष्णार्पणमस्तु। जय श्री कृष्ण।